नमो नमः। यः वयं तद् विचित्रम् उदाहरणं दृष्टवन्तः। तद् लीलावतीस्थम् एव एकम् उदाहरणमस्ति, इष्टकर्मणः उदाहरणमस्ति। पञ्चांशोऽलिकुलात् कदम्बमगमत्रंशः शिलीन्द्रन्तयोः विश्लेषस्त्रिगुणो मृगाक्षिकुटजन्दोलायमानो परः कान्ते केतकमालती परिमलप्राप्तैककालप्रिये दूताहूतैतस्ततो भ्रमजिखे भृङ्गोलिसङ्ख्यां वद इत्यत्र अस्माभिः लीलावतीमध्ये ज्ञातमेव अस्ति, परन्तु तथापि सामान्यतया एकं तस्य अर्थं वदामि। एकः भ्रमरसमूहः आसीत्। तस्मात् यः पञ्चांशादस्य सः कदम्बं गतः, त्रंशः शिलीन्द्रं गतः, अनन्तरं तयोः यः विश्लेषः अस्ति सः मृगाक्षिकुटजं गतः, तथा अपरः एकः दोलायमानः भ्रमरः अवशिष्टः। तर्हि अलिकुलसङ्ख्या का इति वक्तव्यमस्ति। तत्र अलिकुलमानं यावत् तावत् प्रकल्प्यते। यावत् तावत् त्रंशः अधिकं यावत् तावत् पञ्चत्रिंशः अधिकं यावत् तावत् त्रंशः न्यूनं यावत् तावत् पञ्चांशः गुणितं त्रयम् अधिकं रूप एकम् इत्युक्ते यावत् तावत् भविष्यति। यतः यावत् तावतः त्रंशपञ्चांशः गतः, अनन्तरं इत्यादि सर्वं भवति। तदानीं अत्र इदं यावत् तावत् मानं भविष्यति। यतः एवं कृते एव अलिकुलसमूहः लभ्यते व्यस्तविधिना। तर्हि अत्र त्रंशः गता पञ्चांशः गता, तत् विश्लेषत्रिगुणः गता, तदा एकं दोलायनम् अस्ति। तेषाम् एकं द्वयं त्रयं तथा चत्वारि चतुर्णां योगः क्रियते चेत् अलिकुलसङ्ख्या लभ्यते। तदानीं अत्र सर्वं क्रियते चेत् अस्य लब्धम् अनयोः योगं कृत्वा यावत् तावत् 8 भक्तं 15 तथा अधिकं यावत् तावत् द्वयं भक्तं 15 गुणितं 3 अधिकं रूप एकं समानं यावत् तावत्। पुनः एतेषां सर्वेषां पुनः योगः क्रियते चेत् यावत् तावत् 14 भक्तं 15 अधिकं रूप एकम् इत्युक्ते यावत् तावत्। पुनः अत्र यावत् तावत् 14 अधिकं 15 भक्तं 15 इत्युक्ते यावत् तावत्। तर्हि अधुना किं क्रियते? 15 पक्षद्वयं नियते। यावत् तावत् 14 न्यूनं 15 समानं यावत् तावत् 15। पुनः एतत् अव्यक्तं तत्र नीयते चेत् रूप 15 समानं यावत् तावत् एकम्। एतद् अस्माभिः यावत् तावत् मानं 15। तदेव अस्ति अस्माकं
अलिकुलसङ्ख्या तत्र एकवारं उत्थाप्य पश्यामः चेत् अत्र तस्य त्रंशः भवति पञ्चमांशः त्रयं तथा विश्लेषः त्रिगुणः भवति षट् तथा एकम् एतेषां सर्वेषां योगः भूत्वा यावत् तावत् इत्युक्ते पञ्चदश लभ्यते। तर्हि अद्य अस्माभिः लीलावतीस्थमिदम् उदाहरणं दृष्टम्। अधुना मतिरेव बीजमिति वक्तुं किञ्चित् उदाहरणं वदति भास्कराचार्यः, तद्वयम् अग्रिमपर्याये द्रक्ष्यामः। नमो नमः।